सर्वेभ्यः नमो नमः। सुप्रभातं च। अथ भारतीये नाट्यशास्त्रे चित्राभिनयं नाम 25तम अध्यायं शृणुमः। अङ्गाद्यभिनयस्येव यो विशेषः क्वचित् क्वचित् अनुक्त उच्यते चित्रः स चित्राभिनयस्मृतः। उत्तानौ तु करौ कृत्वा पताकौ स्वस्तिकस्थितौ उद्वाहितेन शिरसा तथा चोर्ध्वनिरीक्षणात् प्रभातं गगनं रात्रिं प्रदोषं दिवसं तथा ऋतून् खनान् वनान्तांश्च विस्तीर्णांश्च जलाशयान्। दिशो ग्रहान् स नक्षत्रान् किञ्चित् स्वस्थं च यद्भवेत् तस्य त्वभिनयः कार्यो नानादृष्टिसमन्वितः। एभिरेव करैर्भूयस्नेनैव शिरसा पुनः अधो निरीक्षणेनाथ भूमिस्थान् सम्प्रदर्शयेत्। स्पर्शस्य ग्रहणेनैव तथोल्लुस्सनकेन च चन्द्रज्योत्स्नां सुखं वायुं रसं गन्धं च निर्दिशेत्। वस्त्रावकुण्ठनात् सूर्यं रजो धूमानिलांस्तथा भूमितापमधाश्नं च कुर्याच्छायाभिलाषतः। ऊर्ध्वाकेकरदृष्टिस्तु मध्याह्ने सूर्यमादिशेत्। उदयास्तगतं चैव विस्मयार्थै प्रदर्शयेत्। यानि सौम्यार्थयुक्तानि सुखभावकृतानि च गात्रस्पर्शैः सरोमाञ्चैस्तेषामभिनयो भवेत्। यानि स्युस्तीक्ष्णरूपाणि तानि चाभिनयेत् सुधीः। असंस्पर्शैस्तथोद्वेगैस्तथा मुखविकुण्ठनैः गम्भीरोदात्तसंयुक्तानर्थानभिनयेत् बुधः। साडोपैश्च सगर्वैश्च गात्रैः सौष्ठवसंयुतैः। यज्ञोपवीतदेशे तु कृत्वा राळौ करावुभौ स्वस्तिकौ विच्युतौ हारस्रग्धामार्थान् निदर्शयेत्। भ्रमणेन प्रदेशिन्या दृष्टे परिगमेन च अलपद्मकपीडाथ सर्वार्थग्रहणं भवेत्। श्रव्यं श्रवणयोगेन दृश्यं दृष्टिविलोकनैः आत्मस्थं वा परस्थं वा मध्यस्थं वा विनिर्दिशेत्। विद्युदुदाखनरवा विस्फुलिङ्गार्चिषस्तथा त्रस्ताङ्गाक्षिनिमेषैश्च तेऽभिनेयाः प्रयोक्तृभिः। उद्वेष्टितपरावृत्तौ करौ कृत्वा नतं शिरः असंस्पर्शात् तथानिष्टं जिह्मदृष्टेन कारयेत्। वायुमुष्णं तमस्तेजो मुखतः प्राचनेन च रेणुतोयपदाङ्गाश्च भ्रमरांश्च निवारयेत्। कृत्वा स्वस्तिकसंस्थानौ पद्मकोशावधूमुखौ सिंहर्ष वानरव्याघ्र अश्वपदांश्च निरूपयेत्। स्वस्तिकौ त्रिपताकौ तु गुरूणां पादवन्दने कडकस्वस्तिकौ चापि प्रतोदग्रहणे स्मृतौ। 1 2 3 4 5 6 7 चाष्टवा
नव वा दश वा चैव गणनाङ्गुलिभिर्भवेत् दशाख्याश्च शताख्याश्च सहस्राख्यास्तथैव च पताकाभ्यां तु हस्ताभ्यां प्रयोज्यास्ताः प्रयोक्तृभिः दशाख्यगणनायास्तु परतो या भवेदिह वाक्यार्थेनेव साध्या सा परोक्षाभिनयेन च छत्रध्वजपदाकाश्च निर्देश्यादण्डधारणात् नानाप्रहरणं चाथ निर्देश्यं धारणाश्रयम् एकचित्तो ह्यधो दृष्टिः किञ्चिन्नतशिरास्तथा सव्यहस्तं च संदंशः स्कुर्याध्याने वितर्किते उद्वाहितं शिरः कृत्वा हंसपक्षौ प्रदक्षिणौ अपत्यरूपणे कार्यावुच्छ्रये च प्रयोक्तृभिः अराळं तु शिरस्थाने समुद्वाह्य तु वामतः गते निवृत्ते ध्वस्ते च श्रान्तवाक्ये च योजयेत् सर्वेन्द्रियस्वस्थतया प्रसादेन मुखस्य च विचित्रभूतलालोकैः शरदं तु विनिर्दिशेत् गात्रसङ्कोचनेनापि सूर्याग्निपटसेवनात् हेमन्तस्त्वभिनेतव्यः पुरुषैर्मध्यमोत्तमैः शिरोदन्तोष्टकत्वेन गात्रसङ्कोचनेन च कूजितैश्च ससीत्कारैरथमशीतमादिशेत् अवस्थान्तरमासाद्य कदाचित्तुत्तमैरपि शीताभिनयं कुर्यात् एव व्यसनसम्भवे ऋतुजानां तु पुष्पाणां गन्धाघ्राणैस्तथैव च रूक्षाच्च वायुस्पर्शाच्च शिशिरं रूपयेद्बुधः प्रमोदजननारम्भैरुपभोगैस्तथोत्सवैः वसन्तस्त्वभिनेतव्यो नानापुष्पप्रदर्शनैः स्वेदप्रमार्जनैश्चैव भूमितापैः समीचनैः उष्णस्य वायोस्पर्शेन ग्रीष्मं त्वभिनयेद्बुधः कदम्बनिम्बकुडजैः शाद्वलैसेन्द्रगोपकैः मेघैर्मयूरनादैश्च प्रावृत्कालं प्रदर्शयेत् धाराप्रपतनैरपि विद्युर्निर्घातघोषैश्च वर्षारात्रं समादिशेत् यद्यच्च चिह्नं वेषो वा कर्म वा रूपमेव वा निर्देश्य स ऋतुस्तेन इष्टानिष्टार्थदर्शनात् एतान्यतोऽनर्थवशात् प्रयुञ्जीतरसानुगान् सुखिनस्तु सुखोपेतान् दुःखार्थान् दुःखसंयुतान् यो येन भावेनाविष्टः सुखदेनेतरेण वा तदाहितसंस्कारः सर्वं पश्यति तन्मयम् भावाभिनयं कुर्यात् विभावानां निदर्शनैः तथैव चानुभावानां भावसिद्धिप्रवर्तकम् विभावेनाहृतं कार्यम् अनुभावेन नीयते आत्मानुभवनं भावो विभावः परदर्शनम् गुरुर्मित्रं सखा स्निग्धः सम्बन्धी बन्धुरेव वा आवेद्यते हि यः प्राप्तः स विभाव इति स्मृतः यत्तस्य सम्भ्रमोत्थानैः अर्घ्यपात्रार्चनादिभिः पूजनं क्रियते भक्त्या सोऽनुभावः प्रकीर्तितः एवमन्येष्वपि ज्ञेयो नानाकार्यप्रदर्शनात् विभावो वा विज्ञेयार्थवशात् बुधैः
यस्त्वभिप्रतिसन्देशो दूतस्येह प्रतीयते सोऽनुभाव इति ज्ञेयः परसन्देशदर्शितः एवं भावो विभावो वा अनुभावस्तथैव च पुरुषैरभिनेयः स्यात् प्रमदाभिरथापि वा स्वभावाभिनये स्थानं पुंसां कार्यं तु वैष्णवम् आयतं वा वहित्थं वा स्त्रीणां कार्यं प्रयोगतः प्रयोजनवशाच्चैव शेषाण्यपि भवन्ति हि नानाभावाभिनयैः प्रयोगैश्च पृथग्विधैः धैर्यलीलाङ्गसम्पन्नं पुरुषाणां विचेष्टितं मृदुलीलाङ्गहारैश्च स्त्रीणां कार्यं तु चेष्टितं करपादाङ्गसञ्जारा स्त्रीणां तु ललिता स्मृताः सुधीराश्चोद्धताश्चैव पुरुषाणां प्रयोक्तृभिः नराणां प्रमदानां च भावाभिनयनं पृथक् भावानुभावसंयुक्तं व्याख्यास्याम्यनुपूर्वशः आलिङ्गनेन गात्राणां सस्मितेन च चक्षुषा तथोल्लसनगाच्चापि हर्षं सन्दर्शयेन्नरः क्षिप्रसञ्जातरोमाञ्चा बाष्पेनावृतलोचना कुर्वीत नर्तकी हर्षं प्रीतियुक्तास्मितेन च उद्वृत्तरक्तनेत्रश्च सन्दष्टाधर एव च निःश्वासकम्पिताङ्गश्च क्रोधं चाभिनयेन्नरः नेत्राभ्यां बाष्पपूर्णाभ्यां चिबुकौष्ठप्रकम्पनात् शिरसः कम्पनाच्चैव भ्रुगुडीकरणेन च मौनेनाङ्गुलिभङ्गेन माल्याभरणवर्जनात् आयतस्थानगस्थाया ईर्ष्याक्रोधो भवेत् स्त्रिया निःश्वासोच्छ्वासबहुलैरधो मुखविचिन्तनैः आकाशवचनाच्चापि दुःखं पुंसां तु योजयेत् रुदितेष्वसितैश्चैव शिरोभिहननेन च भूमिपादाभिघातैश्च दुःखं स्त्रीषु प्रयोजयेत् आनन्दजं वार्तिजं वा ईर्ष्यासम्भूतमेव वा यत्पूर्वमुक्तं जुदितं तत्स्त्रीनीचेषु योजयेत् सम्भ्रमावेगचेष्टाभिः शस्त्रसम्पतनेन च पुरुषाणां भयं कार्यं रिपुर्धैर्यबलादिभिः चलतारकनेत्रत्वात् गात्रे स्फुरितकम्पितैः सन्द्रस्तहृदयत्वाच्च पार्श्वाभ्यामवलोकनैः भर्तुरन्वेषणाच्चैव उच्चैराक्रन्दनादपि प्रियस्यालिङ्गनाच्चैव भयं कार्यं भवेत् स्त्रियाः मदा ये विहिता पूर्वं तान् स्त्रीनीचेषु योजयेत् मृदुभिः स्खलितैर्नित्यम् आकाशस्यावलम्बनात् नेत्रावघूर्णनैश्चैव विलग्नैः कथितैस्तथा गात्राणां कम्पनैश्चैव मदः कार्यो भवेत् स्त्रियाः अनेन विधिना कार्या प्रयोगाकारणोद्धिता पौरुषा स्त्रीकृता वापि भावाभिनयनं प्रति सर्वे सललिता भावा स्त्रीभिः कार्या प्रयत्नतः धैर्यमाधुर्यसम्पन्ना भावा कार्यास्तु पौरुषाः। इति भारतीये नाट्यशास्त्रे चित्राभिनयं नाम 25तम अध्यायस्य प्रथमभागः समाप्तः। धन्यवादः।